हाँ हाँ। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। गतदिने महाबलः इति विषये चर्चितम्। महोत्साहः महाबलः। अद्य महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिधृक् इति 32 श्लोकसङ्ख्या। 32तमः श्लोकः। अस्य श्लोकस्य चिन्तनं करणीयमस्ति। ततः पूर्वं महाबलः इति विषये केचन श्लोकाः तत्र चिन्तनीयाः सन्ति। केचन विषयाः सन्ति चिन्तयितुम्। अधुना तदेव उद्घाटयामि। अत्र बल इति शब्दे दृश्यते खलु? आं दृश्यते। बल किञ्चित् इति शब्दस्य विषये तत्र शब्दकल्पद्रुमे वाचस्पत्यं शब्दकल्पद्रुमः इति एतस्मिन् मध्ये बहु अस्ति। अबलस्य बलं राजा, बलस्य बालस्य रुदितं बलं, बलं मूर्खस्य मौनन्तु, तस्करस्य अनृतं बलं। चोर के लिए तस्करः, चोराय मिथ्या एव बलं भवति। अतः एव सः सर्वदा मिथ्या वदति चोरः। पुनः अबलस्य बलं राजा। अबलः अस्ति चेत्, कश्चन वीक् अस्ति चेत् तस्य बलं राजा भवति। सः तस्य कृते बलं ददाति। यथा बली अबलं मर्दयति चेत् राजा दण्डं ददाति। अतः तदेव अस्ति खलु। तथैव भगवानेव तत्र अबलस्य बलमस्ति इति तथा अस्ति। पुनः किमस्ति, क्षत्रियाणां बलं युद्धं विना तत्र क्षत्रियाणां बलं न वर्धते। यथा सज्जनाः भवन्ति चेत् तैः साकं मेलनं, मित्रता। दुर्जनाः सन्ति चेत् तैः साकं युद्धम्, एवं कृत्वा तत्र साम्राज्यविस्तारं कुर्वन्ति स्म। यथा धर्मस्थापनार्थमेव क्षत्रियाणां मुख्य भूमिका भवति। धर्मस्थापनाय एव युद्धं कुर्वन्ति। यथा युद्धं केवलं राज्यसङ्ग्रहणार्थम् अथवा केवलं धनसङ्ग्रहणार्थम् इति यदि कश्चन उद्देश्यं प्राप्य युद्धं करोति तर्हि सः उत्तमराजा नास्ति, उत्तमक्षत्रियः नास्ति। उत्तमक्षत्रियः केवलं धर्मयुद्धं करोति। यदि कश्चन राजा धर्मवान् अस्ति, धर्म आचरति, स्वयमेव तस्य कृते समर्पणं करोति। त्वं तु तव राज्यं तु त्वं धर्मस्थापनं सम्यक् कुर्वन् अस्ति, अहं सम्पूर्णं राज्यं तुभ्यं समर्पयामि, यथा त्वम् आदिशति तथा अहं गच्छामि इति, तथा अहं राज्यभारं करोमि इति सः गच्छति। अस्तु, तत्र क्षत्रियाणां बलं युद्धं, व्यापारश्च बलं विशां, भिक्षाबलं भिक्षुकाणां, शूद्राणां विप्रसेवनं, हरौ भक्तिर्हरेर्दास्यं, वैष्णवानां बलं। वैष्णवानां बलं किमस्ति? हरौ भक्तिः, श्रीहरौ भक्तिः, पुनः दास्यम्, अहं तस्य दासः अस्मि इति बलं हरिः। वैष्णवानां बलं हरिः, हिंसा बलं खलानाञ्च, खलानां दुष्टानां बलं किमस्ति? हिंसा। अतः हिंसया एव ते इतोपि दर्पं प्राप्नुवन्ति, अहम् एवं हिंसाम् अकरवम् इति। तपस्या च तपस्विनां तपस्या बलं भवति। तपस्या च तपस्विनां बलं, वेशश्च वैश्यानां बलं, वेशश्च उत्तमवेषः वैश्यानां भवति। योषितां यौवनं बलं,
प्रतापो भूपानां भूपानां राजानां प्रतापः बलं बालानां रुदितं बलं सतां सत्यं बलं सज्जनानां बलं किमस्ति सत्यमस्ति अतः एव सज्जनाः सर्वदा सत्यं वदन्ति कदापि सत्यं सत्यात् विमुखाः न भवन्ति सत्य से विमुख होने में डरते हैं लोग अतः सतां सत्यं बलं बलमेव बलमेव असतां सदा मिथ्या मिथ्या बलम अस मिथ्या बलमेवासतां सदा मिथ्या असज्जनानां बलं मिथ्या एव भवति अतः एव सर्वदा मिथ्या वदन्ति अनुगमः स्वल्पस्वानाञ्च सञ्चयः अनुगानाम् अनुगमः अनुगानां बलम् अनुगमं ये कुर्वन्ति तेषाम् अनुगमः गमनं बलम् अस्ति स्वल्पस्वानाञ्च सञ्चयः स्वल्पस्वम् इत्युक्ते अल्पबुद्धिः अस्ति चेत् केवलं तेषां सञ्चयः एव बलम् अस्ति सञ्चयः नाम सङ्ग्रहणं वस्तुसङ्ग्रहणम् इति स्वल्पस्वं स्वल्प वस्तु अस्ति चेत् तेषां वस्तुसङ्ग्रहणमेव बलम् अस्ति अल्पवस्तु अस्ति चेत् विद्याबलं पण्डितानां बलमस्ति विद्या वाणिज्यं वाणिजां बलं वाणिज्यं वणिजां बलं वाणिज्यं वणिक् कर्म व्यापारं तत्र वणिजां बलं शश्वत् सुकर्मशीलानां गाम्भीर्यं साहसं बलं शश्वत् सुकर्मशीलानां सर्वदा ये सुकर्म कुर्वन्ति सम्यक कर्म ये कुर्वन्ति तादृशानां गाम्भीर्यं गंभीरता रहता है सर्वदा कुत्र कथं भवितव्यं कहाँ कैसे रहना है कहाँ क्या बोलना है कहाँ कैसे रहना है एतादृशं गंभीरता भवति केन सह कथं भवितव्यं किसके साथ कैसे रहना है कथं कम द्रष्टव्यं किसको कैसे देखना है किसके साथ क्या बात करना है एवं तत्र गंभीरता गांभीर्यं साहसं साहसं बलं साहसं पुनः साहसं नाम सहसा कार्यं कुर्वन्ति सहसा इत्युक्ते किमपि आवश्यकता अस्ति तदा साहसं कुर्वन्ति यथा उदाहरणार्थम् एकः सर्पः स्थितः अस्ति पुरतः बहु समीपे एव अस्ति कः कश्चन बालकः अस्ति सर्पस्य समीपे एव किंचिदपि अजागरूकता भवति चेदपि तत्र सर्पः बालकं दशति अतः तदा सहसा निर्णयः स्वीकर्तव्यः साहसं कर्तव्यं सर्पस्य पृच्छं स्वीकृत्य दूरे तत् क्षेप्तव्यं सर्पं सांप के पूंछ पकड़कर दूर फेंकना होगा वैसा स्थिति है तर्हि तत्र साहसम् इति अपेक्षते किंतु सर्वत्र साहसं न कर्तव्यम् इत्यपि अस्ति साहसं सर्वदा निषिद्धमपि अस्ति साहस को निषिद्ध भी करते हैं यथा उदाहरणार्थं क्रोधः आगतः तत् क्षणमेव किमपि निर्णयं स्वीकृतवान् क्रोधः आगतः सहसा निर्णयं स्वीकृतवान् तदा साहसं न कर्तव्यम् इति अस्ति अत्र साहसं बलं शश्वत् सुकर्मशीलानां साहसं बलं सुकर्म ये कुर्वन्ति सुकर्मशीलानां साहसं बलं भवति कुकर्मशीलानां साहसं बलं न भवति अतः एवमस्ति साहसं गांभीर्यं साहसं बलं धनं बलञ्च धनिनां धनिनां धनमेव बलमस्ति धनियों का धन ही बल है यथा तेषां धनं नष्टमस्ति चेत् यदि कश्चन धनी अस्ति यदि एकवारं धनं सर्वं नष्टम् इति चिन्तयन्तु तर्हि तस्य बलं सर्वं नष्टं भवति यदा चोरः अस्ति सः मिथ्या कथनं त्यक्तवान् चेत् तत् क्षणे तस्य बलं नष्टं भवति अथवा तस्य सत्यम् अवगतम् इति भवति चेत् बलं नष्टं भवति मिथ्या तो सर्वदा न रहस्य रूपेण तिष्ठति तत्तु प्रकाशितं भवति एकस्मिन् दिने अतः एव सर्वेपि चोराः बलं नष्टं कुर्वन्ति नष्ट हो जाते हैं पुनः धनं बलञ्च धनिना शुचीनाञ्च विशेषतः
शुचीनान्त विशेषतः। शुचीनाञ्च विशेषतः बलं विवेकः। शुचीनां शुद्ध जनानामपि विशेषतः धनं बलम् अस्ति, विवेकः बलम् अस्ति। बलं विवेकः शान्तानां, ये जनाः शान्ताः सन्ति तेषां विवेकः बलम् अस्ति। विवेक ही बल है शांत लोगों का। अतः अहं विवेकं विना शान्तः भवामि इति वदामि चेत् न शक्यते, अथवा शान्तः भूत्वा विवेकेन न तिष्ठामि चेत् शान्तिः नश्यति। अहम शान्तः अस्मि, शांत होना चाहता हूँ, शांत रहना चाहता हूँ, किंतु विवेकः नास्ति चेत् शान्तिः न लभ्यते। बलं विवेकः शान्तानां गुणिनां बलमेकता। गुणिनां सज्जनानां सद्गुणयुक्तानां एकता बलमस्ति। एकता नाम एक होना, एकता, एकता गुणीनां बलमेकता। गुणो बलञ्च गुणिनां चौराणां चौराणां चौर्यमेव च। चौराणां बलं चौर्यमेव अस्ति। यदि अद्य आरभ्य सः चौर्यं त्यजति तर्हि तस्य बलं नष्टमिव भवति। अतः एकस्मिन् दिने चौर्यं त्यक्तव्यं भवति। विप्रवाक्यञ्च कापट्यं। विप्रवाक्यञ्च कापट्यम् अधर्म ऋणीनां बलम्। ओ वाक्यञ्च विप्रवाक्यं, विप्रवाक्यञ्च कापट्यमधर्म मृणीनां बलम्। अधर्म कापट्यम ये कुर्वन्ति, कपटता जो लोग करते हैं, अधर्म ये कुर्वन्ति, अधर्म मृणी, अधर्मं ऋणीनां, ऋणिनः ये सन्ति तेषां सर्वेषां बलं विप्रवाक्यमस्ति। ब्राह्मणः, कश्चन सद्ब्राह्मणः किमपि एकं वचनं वदति चेत् सद्वचनं यद् वदति तदेव कापट्ययुक्तानां जनानां बलं भवति। किमर्थं कश्चन एतादृशं सद्वचनं सः वदति, तेषां कपटता नाशं कर्तुं तेषां सहकारः भवति। कोई एक सद्ब्राह्मण अच्छा वचन बोलता है, वो अंदर हृदय में जाकर, हृदये गत्वा अय्यो अहम अपराधं कुर्वन् अस्मि इति भासते। यथा सः विप्रः इति यः भवति, सः धर्म एव पालयति, पुनः धर्ममेव वदति, तस्य रागद्वेषः न भवति। तादृशः विप्रः विना रागद्वेषं सत्यं यदस्ति तद् वदति। अतः एव तत्र विप्राणां, ब्राह्मणानां तत्र बहु गौरवं भारते सर्वत्र प्रयच्छन्ति। आधुनिककाले तथा किञ्चित् परिवर्त्यमानम् अस्ति, किन्तु अधुनापि बहु कश्चन अस्ति, ब्राह्मणः अस्ति चेत् बहु गौरवेण वदन्ति। किन्तु तादृशः सः नास्ति चेदपि, वैसे अध्ययन, ब्राह्मण सदृशम् अध्ययनम् अथवा ब्राह्मण सदृशं योग्यता तस्य नास्ति चेदपि गौरवं बहु प्रयच्छन्ति। किमर्थं? तस्य तादृशं महत्त्वं भारते उक्तमस्ति। किन्तु ये जनाः ब्राह्मणाः सन्ति तेषां कर्तव्यमस्ति सम्यक् रूपेण अध्ययनम् इति, तादृशजीवनं तथा न कुर्वन्ति इति दौर्भाग्यमस्ति। विप्रवाक्यञ्च कापट्यं, पुनः हिंसा च हिंस्रजन्तूनां यथा सिंहव्याघ्रादीनां हिंसा बलमस्ति। सतीनां पतिसेवनं। सती जनाः सन्ति चेत्, सती इत्युक्ते पत्नी, सती, सतीनां पतिसेवनं, पतियों का सेवा करना ही सतियों का बल है। यदि तत्र पति सेवनं कथं बलं भवति? पति सेवनेन पतेः बलं वर्धते खलु। तर्हि पतेः बलं वर्धते चेत् पत्नेः बलं न वर्धते वा इति अस्ति। अतः सेवनं नाम किम् अस्ति? सेवनं नाम केवलं सः संपूर्णं दिनं फिल्म दृष्टा भवति, फिल्म देखने के लिए तत्पर रहता है सः। गृहम् आगत्य केवलं टीवी पश्यति, टीवी पश्यति, तस्य समीपं गत्वा तस्य कृते भोजनं प्रदानं, टीवी सः यथेष्टं पश्यतु इति तदर्थं किञ्चित् करणम्, अथवा तस्य हस्तपादमर्दनम् इत्यादि इति एवं नास्ति। सेवनं नाम
तस्य मनः अपि परिवर्तनं भवति खलु। यदि पतिसेवनं क्रियते, सः दुष्टकार्यं करोति चेदपि ओ एषा प्रीत्या एतावत् कुर्वती अस्ति, मयापि एतस्याः कृते किमपि कर्तव्यम्, इसके लिए मुझे कुछ करना है, ऐसा भाव उत्पन्न होता है, एवं भावः उत्पद्यते। यदि सेवा न क्रियते तर्हि मम कार्यं सुलभं भवति खलु इति चिन्तयति चेत्, मैं सेवा नहीं करूँगी, मेरा कार्य ही अलग है, मैं मेरे मम इव स्वकार्यं करोमि इति चिन्तयति चेत् तत्र भेदः आगतः। पतिः किमपि कार्यं करोति, तत्र फलं एतस्याः न लभ्यते। अतः तत्र यदि एकस्मिन्नेव गृहे स्थित्वा यदि परस्परं सौहार्दता नास्ति, परस्परं स्नेहः नास्ति, अथवा परस्परं समर्पणं नास्ति, समर्पण नहीं हो, तो तदा किं भवति? क्लेशाः वर्धन्ते, कष्टाः वर्धन्ते। अतः एव पतिसेवनं, सतीनां पतिसेवनं बलं भवति। तदेव पुनः वरशापौ सुराणांच, सुराणाम, सुरा देवताः, देवतानां वरशापौ बलं भवति। देवताओं के लिए वर और शाप बल होता है। कश्चन वरं ददाति, यथा इन्द्रः वरं ददाति इति। यथा वयं सरस्वती स्तुतिं कुर्मः, उपासनं कुर्मः, सरस्वती किं करोति? वरं ददाति। वरं ददाति, तर्हि किं कुर्मः वयं? जिह्वा, अस्माकं जिह्वायाः सदुपयोगं कुर्मः। हम अपने जीभ, सरस्वती जिह्वायां तिष्ठति इति वदन्ति। सरस्वती देवी अस्माकं सर्वेषां जिह्वायाम् अस्ति, सः विद्याधिदेवता अस्ति। यदि सरस्वती अनुग्रहः भवति तर्हि सः उत्तम भाषणं करोति, उत्तम वचनं वदति, ज्ञानवान् भवति, ज्ञान प्रवाहः तस्य मुखे भवति, ज्ञान के प्रवाह उसके मुंह में होता है। एवं अस्ति। यदि सरस्वती शापः अस्ति तर्हि जिह्वा दुष्टं वदति, दुष्टं वदति, तस्य दुष्टपरिणामः भवति। एतदेव देवतानां वरम् अस्ति। सुराणां वरशापौ सुराणां च बलमस्ति। सुराणाम्, अतः एव देवता विकोपं न करणीयं, देवता विरुद्धं किमपि न करणीयं। यथा मम उदरे कश्चन देवता अस्ति, देयर इज अ डेटी इन स्टमक, तत्र देवता अस्ति, तस्य विरुद्धं किमपि भोजनं कुर्मः, इफ वी ईट तादृशम, हम ऐसे भोजन करते हैं, उस देवता का अपमान हो, उस देवता के लिए प्रकोप आए, तर्हि सः देवः शापं ददाति, शापं ददाति, तर्हि अनारोग्यं भविष्यति। इत्युक्ते एतस्याः भाषायाः प्रयोगः किमर्थमस्ति? यथा गुड फूड, आधुनिककाले विज्ञानिनः देवता देवता इति शब्दस्य प्रयोगं न कुर्वन्ति। एतत् स्थूलम्, एतस्य स्वभावः एवम् अस्ति, तर्हि एवं विरुद्धपरिणामः भवति इति वदन्ति। किन्तु एतदपि सत्यमेव, किन्तु भारतीयाः दैविकसत्यमपि जानन्ति। यथा स्थूलजगति यदस्ति तदेव दैविकसत्यमस्ति। यथा भारते पूर्वं तथा स्थूलप्रयोगाणां प्राचुर्यं नास्ति। यथा किमपि औषधसस्यानां भवतु, औषध, यथा प्रतिनित्यं वयं हरिद्रायाः उपयोगं कुर्मः, वी यूज हरिद्रा, हल्दी का उपयोग करते हैं। किंतु तस्य आधुनिक विज्ञानिनः यथा प्रायोगिक रूपेण स्थूल स्थूल पदार्थानां सूक्ष्मदर्शक सहायेन, सूक्ष्मदर्शकों के सहायता से, अथवा बहु बहु अन्य अन्य सहायेन यथा प्रयोगं कृत्वा पश्यन्ति, तथा भारते सर्वं न प्रयोगं कृतम्। आयुर्वेदशास्त्रं यद्यदस्ति तत्तु भौतिकसत्यं यथा पश्यन्ति, दैविकसत्यमपि दृष्ट्वा दैव प्रकोप विकोपादि विषये ज्ञात्वा तत् सर्वं वदन्ति। अतः एव तत्र कर्णे कश्चन कौचित् देवता भवतः, कर्ण में देवताएं होते हैं। यदि दुष्टं वचनं शृणुमः तर्हि कर्णे विद्यमान देवतानां विकोपः भवति, ते शापं प्रयच्छन्ति। देवतानां बलमेव तदस्ति, नो चेत् सर्वं नष्टं भवति, सम्पूर्णं जगत् नष्टं भवति चेत् तेषामपि अस्तित्वे क्लेशः भवति, उन देवताओं के लिए भी कष्ट होता है। यथा देवता नाम तादृशमस्ति, तर्हि हिं शाप बलं तत्र तदेव बलमस्ति।
वरशापौ सुराणाञ्च। अतः एव यदि सरस्वती प्रसन्नतां कुर्मः विद्या आयाति। यदि शरीरे अन्य अन्य देवाः सन्ति, गणपति प्रसन्नता यदि भवति तर्हि तत्र सुखी जीवनं, पुनः विद्याबुद्धिः, पुनः परिवार, तत्र सुखी परिवारः भवति, सुखी तत्र पितृदेवता अनुग्रहः प्राप्यते इति वदन्ति। पुनः पितृदेवताः तृप्ताः भवन्ति चेत् उत्तमसन्तानं लभ्यते। पितृदेवता न प्राप् पितृदेवता शापः भवति चेत् संतानेषु तत्र खेदः, द्वेषः, यह संतानम यत् संतानम जो बच्चे होते हैं, यत् संतानम लभ्यते तत्र बहु द्वेषं कुर्वन्ति, बहु क्लेशम् उत्पादयन्ति, अथवा बहु दुष्टाः भवन्ति, अथवा किमपि विकलाः भवन्ति, अङ्गवैकल्यम् अथवा बुद्धिवैकल्यं, मनोवैकल्यम् इत्यादि भवति। पितृदेवताः तुष्टाः भवन्ति चेत् सर्वाङ्गसुन्दरशिशुः, सर्वगुणसम्पन्नः शिशुः भवति। पितृदेवतानाम् अनुग्रहेण वरेण, शापेन तस्य विरुद्धं भवति इत्यादि इत्यादि तत्र दैविकसत्यं वदन्ति। वरशापमेव तेषां बलम्, अतः एव ते वरशापं प्रयच्छन्ति निरन्तरम् इति देवताः। सभी देवताएं वरशाप देते रहते हैं। शिष्याणां गुरुसेवनं, शिष्याः सन्ति चेत् तेषां बलं कथं भवति? गुरुसेवनं। यदि गुरुसेवा नास्ति, गुरोः कृते अप्रामाणिकः कश्चन शिष्यः भवति, तर्हि तस्य जीवनं कथं सम्यक् भवति? सः जीवने कथं विद्यां प्राप्तुं शक्नोति? अतः शिष्याणां गुरुसेवनमेव बलं। यथा सतीनां सतीनां पतिसेवनं बलं भवति, तथैव शिष्याणां गुरुसेवनं बलं भवति। सतीनां पतिसेवनं, यथा पति पत्नी इति सम्बन्धः यः अस्ति भारते, तत्र गुरुशिष्यसम्बन्धवदेव अत्र उक्तमस्ति। अतः एव विवाहपद्धतिः यदा भवति तदा पाणिग्रहणम् इति भवति। यत् यद्यद् भवति तत् उपनयनसंस्कारे ये विषयाः भवन्ति ते एव आचरणानि विवाहसंस्कारे भवन्ति। यथा स्त्रियः कृते विवाहः एव उपनयनसंस्कारः इति वदन्ति। तत्र यथा सतीनां पतिसेवनं बलं भवति, तथैव शिष्याणां गुरुसेवनं बलम् इति अस्ति। बलं धर्मो गृहस्थानां, गृहस्थजनानां कः बलं, किं बलमस्ति? धर्मः बलमस्ति। गृहस्थजनाः अतः एव अहं धर्म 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 इति वदामि। अधुना अहं गृहस्थः अस्मि, मम पत्नी अस्ति, पुत्रः अस्ति, एकः परिवारः अस्ति। बलं धर्मो गृहस्थानां, यदि धर्मः नास्ति गृहस्थेषु तर्हि बलं नश्यति, सम्पूर्णं गृहं नश्यति, सुखं नश्यति, शांति नश्यति। अतः बलं धर्मो गृहस्थानां भृत्यानां राजसेवनं, भृत्यानां सेवकानां राजसेवनमेव बलमस्ति। राज्ञः सेवकाः केचन बलं भवन्ति, तेषां सेवनमेव, सेवा एव बलमस्ति। बलं स्तवः स्तावकानां, स्तवः स्तावकानां, ये स्तुतिं कुर्वन्ति तेषां स्तवः एव बलं। ब्रह्म च ब्रह्मचारिणां, ब्रह्मचारिणां बलं किमस्ति? ब्रह्म। यदि ब्रह्मणि न तिष्ठन्ति, अन्य अन्य विषये स्त्रीचिन्तनं करोति, तर्हि सः ब्रह्मचर्यं नष्टं भवति, सः स्वबलं नष्टं करोति। यदि सः धनस्य विषये ब्रह्मचारी चिन्तयति तर्हि स्वबलं नाशं करोति। अतः एव गुरुकुले भिक्षाद्वारा भोजनं कर्तव्यं, भिक्षाटनं कर्तव्यं। भिक्षाटने यत् प्राप्यते तत् गुरौ समर्प्य तस्य प्रसादरूपेण सेवनं कर्तव्यम् इति भारतीयपरम्परा अस्ति। किन्तु आधुनिककाले बाल्यादारभ्य एव तत्र धनसङ्ग्रहः इति बुद्धिः वर्धते सर्वेषां। यथा धनसङ्ग्रहः, इदं मम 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 इति धनस्य विषये चिन्तनं, तर्हि ब्रह्मचारिणां ब्रह्मबलं भवेत्, सर्वश्रेष्ठं तदेव अस्ति, तदेव प्राप्तव्यम् इति। पुनः अग्रे किमस्ति? यतीनाञ्च सदाचारो,
यतीनां सदाचारः बलं भवति। यति जनाः सदाचारः, न्यासः सन्यासिनां बलं, न्यासः त्यागः सन्यासिनां बलं, सर्वं त्यजन्ति तदेव सन्यासिनी, यावत् त्यजन्ति तावत् बलं वर्धते इति। यथा मातापितरौ त्यक्त्वा गच्छन्ति सन्यासिनः, परिवारं त्यजन्ति, भोजनं तत्र भोजनस्य इच्छां त्यजन्ति, एवमेवं वस्त्रं किमपि सुन्दरं रूपम् एवं त्यजन्ति। अहं सन्यासी अस्मि इति भिन्नरूपेण दर्शनार्थं, समाजे भ्रमः मा भवतु, समाज में भ्रम न हो, समाजे क्लेशः मा भवतु, सन्यासिनः अपि क्लेशः मास्तु, समाजिनामपि क्लेशः, सामाजिकानामपि क्लेशः मास्तु इति सन्यासिनाम् एकः वेषः इति आगतः, तन्मध्ये भवितव्यं। तत्र एषः सन्यासी अस्ति, एते सर्वे संसारिणः सन्ति इति भेदं दर्शयितुं कश्चन वस्त्ररूपं भवति। तस्य धारणं तस्य अनुसरणं कुर्वन् अन्य किमपि इच्छां न संस्थाप्य जीवनं कर्तव्यं, तदेव न्यासः सन्यासिनां बलं। पापं बलं पातकीनां, पातकीनां पापमेव बलमस्ति। यथा पातकी जनाः पापमेव कुर्वन्तः अस्ति, यदि एकं पुण्यकार्यं कुर्वन्ति चेत् तेषां सर्वं गतम् इति भासते, तेषां हृदये कम्पनं भवति। अतः पापीनां कृते पापं त्यजतु इति कथनं बहु कष्टं भवति। यथा उदाहरणार्थं भारते भवतु अथवा सर्वेषु देशेषु, सर्वेषु विश्वे सर्वत्र भवतु, व्यसनं यथा सुरापानं, मद्यपानं भवतु अथवा स्मोकिंग भवतु, सर्वं अनारोग्यकरम् इति यद्यपि अस्ति, तथापि प्रचलनं कथं भवति, तेषां बलमेव तदस्ति। यदि तत् साक्षात् नाशं कुर्मः, यदि साक्षात् बन्द इति भवति, तर्हि सर्वम् अस्तव्यस्तं भवति। अतः पातकीनां तदेव बलमस्ति। अतः एव राक्षसानां गुरुः शुक्राचार्यः इति अस्ति। शुक्राचार्यः महाब्राह्मणः राक्षसानां किमर्थं गुरुः सञ्जातः, किमर्थं सः देवैः साकं युद्धं कर्तुं सः आदिशति इत्युक्ते, तेषां बलमेव तदस्ति, तेषां शरीरमेव तादृशं जातं। तेषां कृते यदि एषः वदति युद्धं न कर्तव्यं, देवताः श्रेष्ठजनाः इति वदन्ति, तर्हि राक्षसाः किं शुक्राचार्यस्य वचनं शृण्वन्ति? एषः तु शुक्राचार्यः महान् धूर्तः अस्ति, एतस्य वचनं श्रोतव्यं वा, छी इति गत्वा युद्धं कुर्वन्ति। तेषां स्वभावः एव तादृशमस्ति, तत्रैव धर्मबोधनं कर्तव्यमस्ति। अतः शुक्राचार्याः गुरु रूपेण सन्ति तस्य कृते। शुक्राचार्य इसीलिए गुरु रूप से हैं उनके लिए, उनको उन्हीं के स्वभाव से चलाना है। युद्धमेव कुर्वन्ति, एवं कुर्वन्तु, कश्चन धर्म वा भवति, कोई धर्म तो कोई ना कोई अच्छा परिणाम तो होगा, उत्तम परिणामो वा भवति। अतः एतन्माध्यमेन करोतु, युद्धमेव कुर्वन् अस्ति। अतः एव तत्र यदा राजा राष्ट्रे नियमानि रचयति, नियम रचना करता है, सः जानाति अत्र राष्ट्रे यदि एतादृशम् आचरणं कुर्वन्ति राष्ट्रस्य हानिः भवति इति, तथापि सः शासनं करोति। दुष्टानां कृतेपि किञ्चित् शासनानि निर्माय तेषां कृतेपि किञ्चित् पोषणं करोति, तेषामपि पोषणं करोति। अतः पापं बलं पातकीनां, सुभक्तानां हरिर्बलम्, उत्तमभक्तानां हरिर्बलं, पुण्यं बलं पुण्यवतां, पुण्य ही बल है पुण्यवतां, प्रजानां नृपतिर्बलं, प्रजानां राजा बलमस्ति, फलं बलञ्च वृक्षाणां, वृक्षाणां बलं फलमस्ति। किमर्थं? वृक्षाणि फलम् उत्पादयन्ति चेदेव तत्र तेषाम् अभिवृद्धिः भवति। फलं नास्ति, यदि फलमेव न भवति वृक्षेषु, तर्हि पक्षिणः नायान्ति, पक्षिणः नायान्ति चेत् तेषां बीजवापनं न भवति, इत्यादि इत्यादि क्लेशाः भवन्ति। अतः फलं बलं वृक्षाणां, जलधीनां जलं बलं, जलधीनाम् इत्युक्ते समुद्रस्य अथवा नद्यः सर्वेषां बलं जलमेव अस्ति। शान्तिर्बलञ्च भूपानां, राज्ञां सज्जनानां शान्तिः एव बलं, विप्राणाञ्च विशेषतः शान्तिः एव बलमस्ति इति ब्रह्मवैवर्ते पुराणे एवमस्ति।
बलस्य विषये बहु उत्तमः व्याख्यानमस्ति इति अहं चिन्तयामि अत्र। अस्तु, स्क्रीन् शेर् जायमानमासीत् खलु? अधुना बुद्धिः इति एकं शब्दं पश्यामः। बुद्धि बहु विस्तारः जातः वा? बहु सम्यक् अस्ति। श्रूयते वा? आम्। फोन् स्क्रीन् दृश्यते वा? आम्, दृश्यते। बुद्धिः इति अस्ति। बुद्धिः, महाबुद्धिः इति अग्रिमं नाम। महाबुद्धिर्महावीर्यो इति अस्ति खलु। महाबुद्धिः, बुद्धिः नाम का? बुद्धिर्मनीषा धिषणा धीः प्रज्ञा शेमुष्मतिः इति तस्य पर्यायशब्दानि। बुद्धिः, मनीषा, धिषणा, धीः, प्रज्ञा, शेमुषी, मतिः इति। शेमुषी, मतिः, प्रेक्षा, उपलब्धि। श्रूयते वा न वा? श्रूयते वा? श्रूयते। अस्तु। बुद्धिः सम्प्रत्यय इत्यनर्थान्तरम्। भूर्भवतीत्यस्ति बुद्ध्यां भवति बुद्धिं प्रतिपद्यते। बुद्धिः बुध्यते अनेन इति, बुध्यते ज्ञायते अनेन, इससे हम जान सकते हैं, इसीलिए बुद्धि। निश्चयात्मिका अंतःकरण वृत्तिः, यत् निश्चयं करोति, इदम् एतदस्ति, अयं गौः, इदं कार्यम्, अहं मनुष्यः, इदं एतत् तत् इति बुद्धिः। तत्र निश्चयात्मिका अंतःकरणवृत्तिः बुद्धिः इति वेदान्तसारः। सविकल्पकज्ञानं, सविकल्पकज्ञानं यथा सम्यक् ज्ञानं यद्भवति तत् बुद्धौ भवति इति चण्डी टीकायां नागभट्टः वदति। सविकल्पकं ज्ञानं। मनीषा, धिषणा, धीः प्रज्ञा इत्यादि बहूनि नामानि सन्ति। प्रतिभा इत्यपि अस्ति, संख्या, आत्मजा, पंडा, पंडा इत्यपि बुद्धेः नाम। विज्ञान पंडा इति, पंडितः इति किमर्थं वदन्ति? बुद्धिमान् पंडितः इति। पंडा अस्य अस्ति, बुद्धिः अस्य अस्ति इति पंडितः। विज्ञानम् इति शब्दरत्नावलिः। अस्य स्वरूपं यथा बुद्धिर्विवेचनरूपा सा ज्ञानजननी श्रुतौ। यथा बुद्धिः विवेचनरूपा अस्ति, विवेकं विवेचनरूपा इत्युक्ते प्रकाशं ददाति, ज्ञानं ददाति। अत्र किमपि अस्ति इति ज्ञायते खलु, तत्तु बुद्धौ भवति। मनः तस्य संग्रहणं करोति। बुद्धिर्विवेचनरूपा सा ज्ञानजननी श्रुतौ। ज्ञानजननी, ज्ञानम् उत्पादयति बुद्धिः इति ब्रह्मवैवर्ते प्रकृतिखण्डे, ब्रह्मवैवर्तपुराणे अस्ति। अस्य अध्यात्माधिभूता अधिदैवतानि यथा, अध्यात्म अधिभूत यथा अध्यात्मं बुद्धिरित्याहुः। षडिन्द्रिय विचाराणि अधिभूतञ्च मन्तव्यं ब्रह्मा तत्राधिदैवतम्। यथा अध्यात्म बुद्धि, अध्यात्म बुद्धिः, अधिदैव बुद्धिः, अधिभौतिक आदिभौतिक बुद्धिः इति त्रिविधं बुद्धिः भवति। अध्यात्म बुद्धिरित्याहुः षडिन्द्रिय विचाराणि। षट् इंद्रिय, मनः, पंच इंद्रियाणि, पुनः तस्य मनसः, ये षड इंद्रियों के जो विचार हैं, विषय है, वो अध्यात्म बुद्धि इति एवं अस्ति। विचाराणि अध्यात्मं बुद्धिरित्याहुः। पुनः अध्यात्म को बुद्धि कहते। पुनः अधिभूतञ्च मंतव्यं ब्रह्मा
अधिभूतञ्च मन्तव्य षडिन्द्रियाणि अधिभूतानि अधिभूत बुद्धि छह इंद्रिय है ब्रह्मा तत्र अधिदैवतम ब्रह्मा एव अधिदैवतम अतः एव ब्रह्मा यथा सृष्टिं सर्वं सृजति इति वदन्ति खलु आदौ विष्णुः भवति विष्णोः नाभि कमलात् नाभि से एक कमल निकलता है नाभिना कमलम उत्पद्यते तत्र ब्रह्मा भवति सः सर्वं सृजति इति वदन्ति खलु तथैव मूलं पुरुषः प्रकृतिः इति भवति ततः ब्रह्मा इत्युक्ते महत् बुद्धिः उत्पद्यते बुद्धि उत्पन्न होता है बुद्धिना एव सर्वमिदं जगत् उत्पद्यते इति बुद्धि से ही सब कुछ बुद्धिना एव सर्वमिदं जगत् ज्ञायते अतः एव तत्र ब्रह्मा तस्य अधिदैवतम् इति उच्यते इति महाभारते अश्वमेधिक पर्व आश्वमेधिक पर्व महाभारते तत्र एवं सा च सात्विक राजसिक तामसिक भेदेन भवति त्रिविधं बुद्धिः भवति सात्विकी यथा प्रवृत्तिञ्च निवृत्तिञ्च कार्य ये भया भये बन्धं मोक्षञ्च या वेत्ति सा बुद्धिः पार्थ सात्विकी एतत् भगवद्गीता वचनम् बुद्धि त्रिविधम भवति प्रवृत्तिंच निवृत्तिंच कहाँ प्रवृत्त होना है कहाँ से निवृत्त होना है कहाँ आगे बढ़ना है कहाँ पीछे हटना है कहाँ चलना है कहाँ रुकना है यह सब प्रवृत्तिंच निवृत्तिंच कार्यंच अकार्यमेव च कार्याकार्ये भया भये कार्य में अकार्य में किम कार्यमस्ति क्या करना चाहिए क्या किम अकार्यम क्या नहीं करना चाहिए कार्यम अकार्यम वो हम नहीं जानते हैं कहाँ भी कुछ भी बोल देते हैं कुत्रापि किमपि वदामः कहाँ भी कुछ भी कर देते हैं तत् अकार्यम अस्ति अकार्यम कार्यम कार्यंच अकार्यमेव च भया भये भयम अभयम किम भयम अस्ति किम अभयम अस्ति यथा इंद्रिय सुखम वयम सुखम इति चिंतायामः इंद्रिय सुखेषु भयम नास्ति अस्माकं हमें भय ही नहीं होता है सुखी होकर भय के बिना ही इंद्रिय भोग करते हैं किंतु अभयम किम अभयम अस्ति यथा सज्जन सहवासः अभयप्रदम अस्ति सज्जनों की सहवास अभयप्रद है किंतु तत्र इंद्रियाणां विलासः नास्ति इंद्रियों की विलासिता नहीं है इसीलिए वहां भय हो जाता है इत्युक्ते भयम यत्र कर्तव्यं तत्र नास्ति यत्र न कर्तव्यं तत्र अस्ति भयम् इंद्रिय सुखेषु भयं भवितव्यं तत्र मोहे भयं भवितव्यं मोह में भय होना है किमर्थं मोहः अधुना अस्ति अधुना सुखम स्यात् किंतु अग्रे दुःखं बहु भविष्यति बहुत दुःख हो जाएगा अतः मोहं त्यक्तव्यम् इति अस्ति तर्हि भये अभये च बंधं मोक्षं च या वेत्ति प्रवृत्ति में मोक्ष है तो प्रवृत्त होना है मोक्षम अस्ति चेत प्रवृत्तम भवेत् बंधम अस्ति चेत न प्रवर्तनम भवेत् मोक्षम अस्ति चेत निवर्तनम न कुर्यात् बंधः अस्ति चेत निवर्तनं कुर्यात् एवमेव कार्य में बंध है किसी कार्य में करते वक्त इसमें बंधन है ऐसा हो तो उसको नहीं करना चाहिए एवं बंधम मोक्षंच या बुद्धि ही वेत्ति सा सात्विकी बुद्धि ही उसको सात्विक बुद्धि कहते हैं सात्विक बुद्धि अस्ति चेत किमपि कार्यं कुर्मः अत्र बंधम अस्ति अत्र मोक्षम अस्ति इति वयं चिन्तयामः यहाँ बंधन है यहाँ मोक्ष है एवं भवति तर्हि तदेव मोक्षं यत्र भवति तदेव कार्यं करोति सज्जन सहवासं करोति सात्विक बुद्धिः पुनः दुर्विषयान् त्यजति सात्विक बुद्धिः दुष्ट स्वभावान् त्यजति सात्विक बुद्धिः तेन किं भवति मोक्षः भवति बन्धनं न भवति सा बुद्धिः पार्थ सात्विकी इति इदमेव भगवान् इति महाबुद्धिः इति यद् वदति इदमेव सात्विक बुद्धिः एव तत्र उच्यते इत्युक्ते सत्त्वरजस्तमो गुण शून्यम एका बुद्धिः अस्ति तत्तु परमात्मा अस्ति साक्षात् इति सात्विकी बुद्धिः राजसी यथा धर्मम् अधर्मञ्च कार्यंच अकार्यमेव च अयथावत प्रजानाति धर्म और अधर्म को कार्य और अकार्य को अयथावत जो जैसा है वैसा नहीं देख रहा धर्ममेव अधर्मम इति चिंतयति धर्म को ही अधर्म चिंतन करना अधर्ममेव धर्मम इति चिंतनम ये तो राजसिकी बुद्धि ही यथा अस्ति तथा न चिंतनम
पुनः इष्टानिष्टविपत्तिश्च व्यवसायः समाधिता संशयः प्रतिपत्तिश्च बुद्धेः पञ्चगुणान् विदुः। तर्हि विपरीतांश्च एवं सा तामसिकी बुद्धिः अयथावत् प्रजानाति बुद्धिः सा पार्थराजसी तामसी यथा अधर्मम धर्ममिति या। अधर्म को ही धर्म मानना, सर्वार्थान विपरीतांश्च सारे अर्थ को विरुद्ध रूप से चिंतन करना। यथा राजसी की बुद्धि यथा अस्ति तथा न चिंतन, जो जैसा है वैसे नहीं चिंतन करना, काल्पनिक रहना। तामसिकं तु विरुद्ध चिंतनमेव भवति। कोऽपि सज्जनः अस्ति स एव दुर्जनः इति चिन्तनं तामसिकी बुद्धिः। कोऽपि सद्विचारः अस्ति तदेव दुर्विचारः इति चिन्तनं तामसिकबुद्धिः। एतेन भवति, इससे होता है। अतः बुद्धिस्वरूपं किम् इति ज्ञानीमः चेत् महाबुद्धिः इति शब्दस्य ज्ञानं भवति। तर्हि भगवद्गीता तस्याः पञ्चगुणं, बुद्धेः पञ्चगुणम् अस्ति। पञ्चगुणाः यथा इष्टानिष्टविपत्तिश्च व्यवसायः समाधिता। इष्ट अनिष्ट विपत्तिः समाधिता संशयः प्रतिपत्तिश्च बुद्धेः पञ्चगुणान् विदुः। पांच गुणों को कहते हैं। यथा इष्ट अनिष्ट विपत्तिः इति प्रथमं गुणम्। इष्टानिष्ट विपत्तिः, किम् इष्टं किम् अनिष्टम् इति तद् दर्शयति। इदं तव इष्टमस्ति, दिस् इस् युवर् फेवरेट्, दिस् इस् युवर् नाट् फेवरेट् इति तत् दर्शयति। पुनः व्यवसायः, दिस् इस् युवर् ड्यूटी, दिस् इस् युवर् नाट् ड्यूटी, एवं व्यवसायः। समाधिता, समाधिता इत्युक्ते कान्सन्ट्रेशन्। संशयः, ओ त्वम् एतद् विषये न जानाति, यू डोंट नो अबाउट दिस। निश्चयः नास्ति, यू डोंट हैव एनी कंक्लूजन इति संशयः इत्यपि बुद्धिः निश्चयितरूपेण दर्शयति। यदा संशयः भवति तदा कार्यं मा करोतु, संशय हो तो उसमें प्रवृत्त मत हो। अतः बुद्धिः सम्यक् करोति खलु। यदि वयं न जानीमः मम संशयः अस्ति एतस् विषये, मुझे इस विषय में संशय है, यही हम नहीं जानते हैं, मम तु निश्चयः अस्ति, मम तु पूर्णं ज्ञानम् अस्ति इति चिन्तयामः चेत् बुद्धिः सम्यक् नास्ति इति अर्थः। संशयः ज्ञायते, ओ एतत् तु अहं न जानामि। यथा भगवत स्वरूपस्य विषये, भगवत स्वरूप के बारे में मैं खुद ही कुछ भी वर्णन कर रहा हूँ, किमपि वर्णनं करोमि, एवं चेत् नास्ति। ओ भवतः निश्चयः नास्ति, संशयः अस्ति, अतः जागरूकः भवतु इति बुद्धिः वदति। प्रतिपत्तिश्च, प्रतिपत्तिः इत्युक्ते निश्चयः इति, निश्चय होना। बुद्धेः पञ्चगुणान् विदुः, बुद्धि का 5 गुण है। इति महाभारते मोक्षधर्मः। इष्टानिष्ट विपत्तिः, इष्टानिष्टानां विशेषाणां नाशः। निद्रारूपा वृत्तिरित्यर्थः। अस्तु, एवं तत्र बुद्धेः विषये बहु अस्ति। महाबुद्धिः अस्ति भगवान् इति, तद्विषये चिन्तयामः। श्वः अपि, कल भी चिन्तन करेंगे। एकं मह्यं चिन्तनीयम् इति अस्ति। यथा अस्माभिः तत्र उत्तमं किमस्ति इति तत्र अस्माकं कर्तव्यानुगुणं गन्तव्यमस्ति। तदा एव एतत् सर्वं ज्ञायते, ये सब कुछ जान सकते हैं। समयः अपि जातः। तदेव एतादृश इच्छा भवेत्। कियदपि चर्चां कुर्मः, कितना भी चर्चा करते हैं, पुनः अपि ज्ञातव्यमस्ति खलु। इदमेव ज्ञातव्यम्, अच्छे तरीके से सम्यक् रूपेण ज्ञातव्यम्, यथा मनसि धारणं भवेत्। अस्माभिः एवं नास्ति कि यत् समाजे पश्यामः, बहु जनाः बहुविध व्याख्यानं कृत्वा बहुत सारे नए नूतन विचारान् उत्पादयन्ति। नए रिलीजियस, न्यू रिलीजियंस पैदा हो रहे हैं। गृहे गृहे एकैकं रिलीजियन अस्ति आधुनिक काले। एवरी होम इज डिफरेंट रिलीजियन इति। यथा अस्मिन् गृहे यदाचरणमस्ति तस्मिन् गृहे तस्य विरुद्धमस्ति, तदेव रिलीजियन् इति चिन्तयन्ति।
तदेव भगवत मार्गः इति चिन्तयन्ति। वैसे घर घर में अलग अलग है, किन्तु यत् सनातनमस्ति, यस्य आदितः यत् अस्ति, यत् सर्वदा सत्यमस्ति, तस्य अनुसरणं कर्तव्यं चेत् तादृशं जीवनं, तादृशम् अध्ययनं भवेत्। अस्माकम् आचरणानि यद् पूर्वस्मात् पूर्वजैः प्राप्तं तदपि अनुसृत्य, उसको अनुसरण करते हुए सत्यम किमस्ति, कुत्र कः विकारः जातः, कहाँ क्या विकार हुआ, कुत्र किमर्थम् एवं कन्फ्यूजन्स् समाजे सन्ति, समाजे किमर्थम् एवं भ्रमः विभ्रमः अस्ति, एतत् सर्वं ज्ञातव्यं। तदर्थम् अस्माभिः अस्माकं जीवनं मिथ्या न भवेत्। यद्यद् वयम् आचरणं कुर्मः तस्य तत्त्वं जानीमः। वी शुड नो वाट् वी आर् डूइङ्ग्, ज्ञात्वा कर्तव्यम् इति। यत्तु विज्ञानेन करोति तत्तु वीर्यवत्तरं भवति इति उपनिषद् वाक्यमस्ति। यत् ज्ञानेन वयं कुर्मः, वाट् वी डू विथ नॉलेज, तत्तु वीर्यवत्तरं भवति, वह बहुत ही बलवान हो जाएगा तत्कार्यम्। अतः तथा भवितव्यम् इति अस्ति। अस्तु, भवतु अत्र समापयामि। श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु।